ओंकार बिंदु संयुक्तं नित्यं जानन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण पंचम स्कंद पंचदश अध्यायः। भरतवंशर वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीशुक उवाच भरतस्यात्मजः सुमतिर्नामाभिहितो जम उहावभाव केचित् पाखण्डेन ऋषभपदम् अभिमनुवर्तमानं चानार्या अवेद समाम्नातां देवतां स्वमनीषया पापीयस्या कलौ कल्पयिष्यन्ति। तस्मात् वृद्धसेनायां देवताजिन्नाम पुत्रो अभवत्। अथा सूर्यां तत्तनयो देवद्युम्नस्ततो धेनुमत्यां सुतः परमेष्टि तस्य सुवर्चलायां प्रतिह उपजात। ज आत्मविद्यामाख्याय स्वयं संशुद्धो महापुरुषम् अनुसस्मार। प्रतिहात् सुवर्चलायां प्रतिहर्तादस्त्रय आसीन्यज्ञाको विदा सुनवः प्रतिहर्तृः श्रुत्याम् अजभू मानाप वजमनीचाताम्। भुम्न ऋषिकुल्यायाम् उद्गीथस्ततः प्रस्तावो देवकुल्यायां प्रस्तावानिजुत्यायां हृदयज आसीत् विभुर्विभोरत्यां च पृथुसेनस्तनस्माक्तम् आकुत्यां यज्ञे नक्तात्। दूतिपुत्रो गयो राजर्षिप्रवर उदारश्रवा अजायत साक्षात् भगवतो विष्णोर्जगत्रीरक्षिषया गृहीत सत्त्वस्य कलात्मवत्वादिलक्षणेन महापुरुषतां प्राप्तः। स वै स्वधर्मेण प्रजापालनपोषण उपलालनशासनलक्षणेन ज्यादिना च भगवती महापुरुषे परावरे ब्रह्मणि सर्वात्मनार्पित परमार्थलक्षणेन ब्रह्मविचरणानुसेवया अपादित भक्तियोगेन च अभिघ्नसः परिभाविताति शुद्धमति रूपरातान्यात्म आत्मनि स्वयंभू उपलभ्यमान ब्रह्मात्मनो भवोपि निरभिमान एवाव
जुगुपत् तस्येमां गाथां पाण्डवेय पुराविद उपगायन्ति। गयं नृपः प्रतिजाति कर्मभिः जज्वाभिमानी बहुविधर्मगोप्ता समागतः श्रीशतश सप्ततिशतां सत्सेवकन्यो भगवत्कलामृते जम् अभ्यसिञ्चन् परया मुदा सतिः सत्याशिषो दक्षकणः सरिद्भिः जस्य प्रजानां दुदिहे धराशिषो निराशिषो गुणवत्सस्मृतोधा छन्दांश्च कामस्य तजस्य कामान् दुदुहुराजहुरथो बलिं नृपा प्रत्यञ्चिता जुधि धर्मेण विप्रा जदाशिषां षष्ठं मंसं परेत्य जस्याध्वरे भगवान् अध्वरात्मा मोघो निमाद्यत्युरुषोमपीठे श्रद्धा विशुद्धा चलभक्तियोग समर्पितेज्या फलमाजहार जत्कृणनाद बर्हिषि देवतीर्जं मनुष्यवीरुत्तृणमा विरिञ्चात् प्रियते सद्य सह विश्वजीवः प्रीतः स्वयं प्रीतिमगाद्गयश्च जत्कृणनाद बर्हिषि देवतीर्जं मनुष्यवीरुत्तृणमा विरिञ्चात् प्रियते सद्य सह विश्वजीवः प्रीतः स्वयं प्रीतिमगाद्गयश्च गयात् गयन्तं चित्ररथ सुगतिरवरोधन इति त्रयः पुत्रा बभ्रु बुश्चित्ररथा दुर्नायां सम्राडजनिष्ठ तत उत्कलायां मरीचिर मेरी चे बिन्दुमत्यां बिन्दुमानुदपयद्यत तस्मात् सरघायां मधुरनामा भवन् मधोः सुमनसि विरवतस्ततो भोजायां मन्थु प्रबन्थु जज्ञाते मन्थो सत्यायां भौवनस्ततो दूषणायां त्वष्टाजनिष्ठ त्वष्टुर्विरोचनायां विरोजो विरोजश्च शतजित् प्रवरं पुत्रशतं कन्या च विशुच्यां क्रीडजातं तत्रायं श्लोकम् प्रयव्रतं वंशमिमं विरजश्च रमोद्भवः अकरोत् अदत्यलं कीर्त्या विष्णुः सुरगणं यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे प्रियव्रतवंशानुचरितं कीर्तनं नाम पञ्चदशोऽध्यायः। भीमस्यापि रणे भङ्गो मुने अपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।